श्री प्रत्यंगिरा स्तोत्रम् मंत्रस्थं सुखासीनं भगवन्तं महेश्वरं समुपागम्य देवेशं पार्वती परिपृच्छति। देव्युवाच धारणीया महाविद्या प्रत्यंगिरा सुबोधया नरनारी हितार्थाय भावानां रक्षणाय च राज्ञां च मण्डलीकानां च दीनानां च महेश्वर विदुषां च द्विजादीनां विशेषानार्थसादिनी महाभयेषु घोरेषु विद्युदग्निभयेषु च व्याघ्रदंष्ट्राकराघाते नदीनदसमुद्रके श्मशाने दुर्गमे घोरे संग्रामे शत्रुसङ्कटे आभिचारेषु सर्वेषु रणराजकुलेषु च धारिता पाठिता देवी समेहितफलप्रदा पाठिता साधकेन्द्रेण कारयेत् स्वान् मनोरथान् सौभाग्यजननीं नित्यं तॄणां वस्यकरीं तथा तां सुविद्यां सुरश्रेष्ठ गतयस्व मयि प्रभो। श्रीभैरव उवाच साधु साधु महाभागे जन्तूनां हितकारिणी त्वद्वाक्येन सुरारिग्रे कथयामि न संशयः। देवी प्रत्यंगिरा विद्या सर्वग्रह निवारिणी वर्धिनी सर्वदुष्टानां सर्वपापप्रणाशिनी सौभाग्यजननी देवी फलपुष्टिकरी तथा चतुष्पदेषु घोरेषु वनेषु भवनेषु च राजद्वारेषु दुर्भिक्षे महाभय उपस्थिते पठिता पाठिता विद्या सर्वसिद्धिकरी स्मृता लिखित्वा च करे कंठे बाहौ शिरसि धारयेत् मुच्यते सर्वपापेभ्यो मृत्युर्नास्ति कदाचन धारयेद्योगमुक्तो यस्तस्य रक्ष भवेत् ध्रुवम् धारिता वार्चिता विद्या प्रत्यंगिरा सुबोधिता गृहे चैवाष्टसिद्धिश्च देवराक्षसपन्नगाः ततस्य पीडां कुर्वन्ति ये चान्ये पीटकग्रहाः विद्यानामुत्तमा विद्या पाठिता वार्चिता सदा यस्यांगस्था महाविद्या प्रत्यंगिरा सुभाषिता सिद्धा सुसिद्धिता नित्या विद्येयं परमा स्मृता श्रीमता घोररूपेण भाषिता घोररूपिणी प्रत्यंगिरा मया प्रोक्ता रिपून् हन्यात् न संशयः। हरिचन्दनमिश्रेण घोरोचन कुङ्कुमेन च लिखित्वा पूर्जपत्रेषु धारणीया सदा नृभिः पुष्पैर्धूपैर्विचित्रैश्च पल्युपोहारपूजनैः पूजयित्वा यथा न्यायं शान्तकुम्भेन वेष्टयेत् धारयेत्यजिमां विद्यां निश्चितां रिपुनाशिनीं विलयं यान्त्रिपवः प्रत्यंगिरा विदानतः यद्यत् स्पृशति हस्तेन यद्यद्गागति जिह्वयाः अमृतं तद्भवेत् सर्वं मृत्युर्नास्ति कदाचन कर्मणा यो जपेद्यस्तु कृत्रिमं दारुणं सदा भक्षितं तृप्तिमध्यासु नरस्तस्य सुसुव्रते तथास्यां पट्यमानायां जीर्यते नात्र संशयः। नृणां रक्षाकरी देवी सर्वसिद्धिकरी स्मृता सर्वव्याधिकरी विद्या सिद्धिदात्री महेश्वरी प्राप्नोति वसुधां सर्वं रिपुहस्तकतां श्रियम् वसास्तस्यैव तिष्ठन्ति शत्रवः प्राणहारकाः अभ्यस्यतां याति विद्या प्रसादतमना शृणु अपला च वशात्यस्य सुन्दर्यप्रियदर्शना चराचरमिदं सर्वं सशैलवनकाननम् नरनारी समाकीर्णं साधकस्य च सुव्रते सर्वत्र वसतां यान्ति यजमानस्य नित्यशः कोकलस्य प्रभावेन प्रत्यंगिरा प्रभावतः त्रिपुराचमयं दत्तम् एतद्विद्या प्रभावतः निर्जितास्त्रासुराः सर्वे देवैर्विद्याभिमानिभिः कोलकं च प्रवक्ष्यामि भैषज्यं ते सुव्रते पंचवर्णैः पंचतले द्वारर्धे द्वारशोभितम् द्वात्रिंशत्पत्रमध्ये तु लिखेन् मन्त्रस्य दैवतम्
कूटस्थं कुरुते दिक्षु विदिक्षुर्बीजपञ्चकम् फट्कारेण च संयुक्तं रक्षेच्च साधकोत्तमः विष्णुक्रान्तां मदनकं कुङ्कुमं रोचनं तथा आरुष्करं विशारिष्टं सिद्धार्थं मालती तथा एतद्द्रव्यगणैर्भद्रे कोळमध्ये निधापयेत् संभृतं धारयेन्मन्त्री साधको मन्त्रवित् सदा अधुना सम्प्रवक्ष्यामि प्रत्यङ्गिरां सुभासिताम् दिव्यैर्मन्त्रपदैश्चिन्तैः सर्वोपायैः सुखप्रदैः पठेद्रक्षाभिधानेन मन्त्रराजः प्रकीर्तिताः। सुमुखीकरणस्तोत्रम् सर्वकार्याभिविजयम् सदारोग्यम् शिवे शृणु। ॐ सर्वविघ्नकृद्भ्यः सर्वभूतेभ्यो हुं फट् स्वाहा। सुमुखीकरणस्तोत्रमन्त्रस्य दीर्घतमा ऋषिः ककुच्छन्दः शूलिनी देवता तत्प्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम् ध्यायेद्धेमसहोपलासनपरे कन्याजलालङ्कृते पञ्चब्रह्ममुकामरैर्मुनिगणैः सेव्ये जगन्मङ्गले आसीनां स्मितभाषणां शिवसखीं कल्याणवेशोज्ज्वलां भक्ताभीष्टवरप्रदाननिरतां विश्वात्मिकां शूलिनीम्। ओंकारपीठमध्यस्थे ओषधीशमहोज्ज्वले ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिं च देहि मे। श्रीपूर्णे श्रीपरे श्रीशे श्रीप्रदे श्रीविवर्धने ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिं च देहि मे। कामेशि कामरसिके कामितार्थफलप्रदे ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिं च देहि मे। मायाविलासचतुरे माये मायाधिमायिके ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिं च देहि मे। चिन्तामनेऽखिलाभीष्टसिद्धे विश्वमङ्गले ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिं च देहि मे। सर्वबीजाधिपे सर्वसिद्धिदे सर्वरूपिणी ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिं च देहि मे। ज्वलत्तेजस्त्रयानन्तकोटिकोटिसमुद्युते ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिं च देहि मे। ज्वररोगमुखापत्ति भञ्जनैकधुरन्धरे ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिं च देहि मे। लक्ष्यलक्ष्ये लयातीते लक्ष्मीवर्गधरे क्षणे ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिं च देहि मे। सुराङ्गनानन्तकोटिव्यावृताशेषजालके ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिं च देहि मे। पिलीलिङ्गादिदिक्स्थाननियताराधनप्रिये ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिं च देहि मे। निर्मले निर्गुणे नित्ये निष्कले निरुपद्रवे ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिं च देहि मे। दुर्गे दुरितसंहारे दुष्टतूलान्त्यपावके ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिं च देहि मे। तमामये तमासेव्य तमावर्धनतत्परे ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिं च देहि मे। ग्रसिताशेषभुवने ग्रथिसंध्यर्नशोभिते ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिं च देहि मे। हंसतार्क्ष्यवृषारूढौ आराधितपदद्वये ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिं च देहि मे। हुङ्कारकालदहन भस्मीकृतजगत्त्रये
ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे फट्कारचण्डपवनोद्धासिताखिल विग्रहे ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे स्वाकृते स्वामि पादाब्ज भक्तानाम् स्वाभिवृद्धये ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे हालाहलविषाकारे हाटकारुणपीटके ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे मूलादिब्रह्मरन्ध्रान्तम् मूलज्वालस्वरूपिणी ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे वषडादिक्रियाषड्गमहासिद्धिप्रदे परे ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे सर्वविद्वन्मुखाम्बोजदिवाकरसमुद्युते ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे नानामहीपहृदय नवनीतद्रवानले ऐश्वर्यमायुरारोग्यमिष्टसिद्धिम् च देहि मे अशेषज्वरसर्पादिचन्द्रोपलशशिद्युते ऐश्वर्यमायुरारोग्यमिष्टसिद्धिम् च देहि मे महापापौगकलुषक्षालनामृतवाहिनी ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे अशेषकाय सम्भूत रोगधूलानलाकृते ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे औषधीकोटिदावाग्निशान्तिसम्पूर्णवर्षिणी ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे तिमिरारातिसंहार दिवानाथ शताकृते ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे सुधाग्रजिह्वा भक्त्यग्र सुदीपे विश्ववाक्प्रदे ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे आरात्यवनिपानीक तुलोच्चाटमहानिले ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे समस्तमृत्युतुहिन सहस्रकिरणोपमे ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे जगत्सौभाग्यफलदे जङ्गमस्थावरात्मके ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे सुभक्तहृदयानन्द सुखसंवित्स्वरूपिणी ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे धनधान्याब्धिसमृद्धिचन्द्रकोटिसमोदये ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे सर्वजीवन्मधेन्वग्र समुच्यानिलवत्सके ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे तेजःकनमहावीर समाभीतान्त्यपावके ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे नानाचराचराविष्ट दाहोपशमनामृते ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे सर्वकल्याणकल्याणे सर्वसिद्धिविवर्धने ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे सर्वेषि सर्वहृदये सर्वाकारे निराकृते ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे अनन्तानन्तजनके अभूते आत्मनायिके ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे रहस्यादिरहस्यात्मरहस्यागमपालके ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे आचारकरणातीते आचार्यकरणामये ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे सर्वरक्षाकरे भद्रे सर्वरक्षाकरे तुले ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे सर्वलोके सर्वदेशे सर्वकाले सताम्बिके ऐश्वर्यमायुरारोग्यम् इष्टसिद्धिम् च देहि मे आद्येनादिकलाविशेषविवृतेनन्ताखिलात्मा कृते आचार्याङ्घ्रिसरोजयुग्मशिरसा मापूरिताशामृते संसारार्णवरारणोद्यतकृपा सम्पूर्णदुष्ट्यानिशम् दुर्गे शूलिनि शङ्करि स्नपय माम् त्वम् भावसंसिद्धये
इति परमशिवाय सुमुखो महाशक्तयः स्तुतिमतिशयसौख्यप्राप्तयेजोऽनुवात्र स्मरति जपति विद्वत्संवृतो शेषलोकम् निखिलमुखमवाप्य श्रीशिवाकारमेति।